आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति आसो वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतप आयतनं वेद आयतनवान् भवति आपो वै अमुष्यतप आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्य आयतनं वेद आयतनवान् भवति आपो वै संवत्सराय सतनं वेद आयतनं भवति य एवं वेद योऽप्सुना वा प्रतिष्ठितान् वेद प्रत्यव्यतिष्ठति किं तद्विष्णोर्फलमाहुः का दीप्तिः किं परायणम् एको यद्धार्थय देवः रेजसि रोदसी उभे वाताद्विष्णोर्फलमाहुः अक्षरा दीप्तिरुच्यते त्रिपदाधार्थय देवः यद्दिष्टोरेक्तमुत्तमम् आतनुष्वा प्रतिनुष्वा प्रमादाम सम्भमा आदित्ये चन्द्रवर्णानां दर्पमादेहि यं पुमान् शिक्षगितं सूर्यगतं चन्द्रमसे रसंहृदि वारागं जगन्नेकियं जनयोगे एको रुद्र उच्यते राजाधिराजाय प्रसन्नसामिने नमो वै श्रवणाय कुर्महे समे कामाय मह्यं कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तत्सर्वम् ॐ तत्सत्यम् ॐ तत्पुरो नमः अन्तर्बहिष्यभूतेषु शुभायं विश्वमूर्तिषु त्वं यज्ञस्त्वं स्वम् इन्द्रस्वं रुद्रस्वं विष्णुस्वं ब्रह्मस्वं प्रजापतिः त्वं पावो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरूप ईशानस्य सर्वविद्यानाम् ईश्वरं सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मोऽस्तु सदा शिवम् ॐ श्री सत्यप्रभाद्रे स्वामी प्रीत्यतं श्री रामानुज स्वामी प्रीत्यतं श्री अम्लांजनेय स्वामी प्रीत्यतं श्री गायत्री माता प्रीत्यतं श्री राधाकृष्ण प्रीत्यतं श्री अन्नपूर्णा माता प्रीत्यतं सुवर्ण दिव्य मंत्र पुष्पमहं समर्पयामि।